यो यो न प्रचोदयात्। ॐ आनन्दरूपाय नमोऽस्तु परमात्मने ज्योतिर्मयस्वरूपाय विश्वमाङ्गल्यमूर्तये प्रकृति पञ्चभूतानि ग्रहालोकासरास्तदा निशकालश्च सर्वेषां सदा कुर्वन्तु मङ्गलम्। रत्नाकरादौतपदा हिमालयकिरीटिनीं ब्रह्मराजर्षिरत्नाढ्या वन्दे भारतमातरम्। ईशावास्यमिदं सर्वं यत्किञ्च जगत्यां जगत् तेन कृत्तेन पुञ्जिता मातृता सस्यचित्तनं सङ्कर्षत्वं सम्पदत्वं शम्भो मनासि जानता। देवाभागे यथा पूर्वे सञ्जानना उपासते समानो मन्त्रसमिति समानि समानं मनसः चित्तमेषा समानं मन्त्रमपि मन्त्र एव समानेन वो हविषा जुहोमि समानी वा आहुति समाना हृदयानि वा समानमस्तु वो मनो यदा वासु सभासति असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्यो मा अमृतं गमय। पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। न त्वहं कामये राज्यं न स्वर्गं न पुनर्भवं कामये दुःखतप्तानां प्राणिनामार्तिनाशनं जीवने यावदादानं स्यात्प्रदानं तदोदितम्। इत्येषा प्रार्थना स्माकं भगवन् परिपूर्यताम्। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ